महाविष्णु। अब मंत्र रिपीट करना, ठीक है। हिरण्य गर्भ गर्भस्थं हेमबीजं विभावसोः अनंत पुण्य फलतम् अतः शांतिं प्रगच्छते दशानां पूर्वेषां दशानां परेषां आत्मनश्च एकविंशति कुल उत्तारण द्वारा नित्य निरतिशय आनंद शाश्वत ब्रह्मलोक अवाप्त्यर्थं महाविष्णु प्रीत्यर्थे युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोक जिगीषया विश्वंभराः सर्वभूताः साक्षिण्यः सर्वदेवताः इमां कन्यां प्रजासहत्व कर्मभ्यः प्रतिपादयामि। थोड़ा पानी मंत्र चलो। प्रतिपादयिष्ये देवस्य त्वा सवितुः प्रसवे अश्विनोः बाहुभ्यां पूष्णः हस्ताभ्यां प्रजापतये कन्यां तेन अमृतत्वम् अस्यां वयोधात्रे मयः मह्यम् अस्तु प्रतिग्रहीत्रे कैदं कस्मादात् कामः कामाय कामो दाता कामः प्रतिग्रहीता कामं समुद्रम् आदिशा कामेन त्वा प्रतिगृह्णामि कामैतत्ते एषा ते कामदक्षिणा उत्तानि त्वा आङ्गीरसः प्रतिगृह्णामि